अस्तु नूतनगृहप्रवेशं गृहं मिलित्वा मिलितुं कष्टम् अनुभवितं वा आम् किञ्चित् कष्टम् अभवत् चिन्ता मास्तु महती समस्या नास्ति हार्दिकमङ्गलवादे युवा नूतनगृह धन्यवादः धन्यवादः स्वागतं कृपया आगच्छतु आवां योगयोः नूतनगृहं दर्शय धन्यवादः युवयोः गृहं बृहत् आसीत् गृहस्य वातनम् अपि सम्यक् अस्ति आम् बहु सुन्दरम् अस्ति तव गृहे वास्तुविद् कः मम गृहस्य वास्तुविद् चन्द्रशेखरमहोदय गृहस्य अन्तः परिसरः वातावरणं च विशिष्टम् अस्ति कति मासे गृहस्य निर्माणम् अभवत् एकवर्षं समीपे आसीत् एषः सेनप्रकोष्ठः वा न एतत् संस्कृतप्रकोष्ठम् अस्ति पश्यतु संस्कृत जयत संस्कृतम् इति लिखितवान् एतस्य प्रकोष्ठस्य विशेषं किम् एतत् संस्कृतप्रकोष्ठं केवलं संस्कृताय संस्कृतभाषायाय समर्पितम् संस्कृतभाषाय वर्धनार्थ उपयोगं करिष्यामः अत्र संस्कृतभाषां बहु पुस्तकानि सन्ति संस्कृतभाषां चित्रे छात्रेभ्यः पाठयिष्यामः कर्तुम् इति मम आशा युवयोः कार्यक्रमः अति उत्तमम् अस्ति अहमपि भागं स्वीकर्तुम् इच्छामि किम् अहं मम पुत्राः संस्कृतम् अभ्यासार्थं प्रेषितुं शक्नोमि वा अवश्यम् अवश्यम् अहं मम पत्नीं प्रवेशयिष्यामि अवश्यम् अवश्यम् धन्यवादः कृपया स्वीकरोतु उपहार आवश्यकं नास्ति मास्तु चिन्ता मास्तु कृपया स्वीकरोतु स्वीकरोतु धन्यवादः कृपया सर्वे जनाः भोजनं करोतु धन्यवादः धन्यवादः भोजनं बहु रुचिकरम् अस्ति धन्यवादः धन्यवादः आगमनार्थ धन्यवादः आगमनार्थ धन्यवादः नमस्ते धन्यवादः नमो नमः तथापि सेवितो